यदुत्तरकं सदस्तं विचक्रमाणस्तेदोरगाय विष्णोर्राटमसि विष्णो पृष्ठमसि विष्णो सत्ते स्तो विष्णो सुरसि विष्णो द्रोमसि वैष्णवसि विष्णवे त्वा तदस्य प्रियमपि पादोऽस्य नरो यत्र देवयुभो वदन्ति पुरक्रमसैबन्धरित्ता विष्णो पदे परमे मद्भवत्साः प्रदद्विष्णस्तवते वीर्याय मृगो न भीमकुचरो गिरिष्टाः यस्य ऋषिऋषि विक्रमणे सदक्षयन्ति भुवनानि विश्वा परमात्रया तनवारुदाननते मयि त्वन्मश्मन्ति उभेते वित्मऋषि पृथिव्या विष्णुदेवत्वं परमस्य विश्वे विचक्रमे पृथिवीमेषयेतां क्षेत्राय विष्णुर्मनसेदसस्यन् ध्रुवासस्य कीरयोजनास वृक्षदिगं सुदिनिमाचकार तैर्देव पृथिवीमेष एतामिचक्रमे शतर्चसं मयित्वा प्रविष्णुरस्तदवसस्तवीयान्ते षड्गुह्यस्य वीरस्य नाम वरं विष्णुर्वरेण्यं वर्गो माया च धीमहि तन्नो विष्णु प्रचोदयात् सहस्रशीर्षा पुरुषः सहस्राक्षः सहस्रभान् सभूमि विश्वतो ऋत्वा अत्यधिष्ठदशाङ्गुलं पुरुष एवेदकं सर्वं यद्भूतं यस्य भव्यम् उतामृतत्वशेषानः यदन्येनातिरोहति एतावानस्य महिमा अतोऽध्यायागुस्य पुरुषः पादोऽस्य विश्वाभूतानि त्रिपादस्यामृतं दिवि त्रिपादूर्ध्वोदयेत्पुरुषः पादोऽस्नेहाद्भवात् पुनः ततो विश्वङ्गक्रामतो शासनानशने अभि तस्मात् विराडजायत विराजोऽधिपुरुषः सजातोऽस्य ऋष्यत पश्चाद्भूमिमदोपुरः यत्पुरुषेण अविशा देवायज्ञमतन्वत वसन्तोऽस्यासीदाज्यो ग्रीष्मयुद्धस्य सप्तास्यासन् परिदयः त्रिसप्तसमिधकृताः देवायज्ञं तन्वाना अभद्रं पुरुषं वसुं तं यज्ञं परेशि प्रोक्षन् पुरुषं जातमग्रतः तेन देवा अयजन्त साध्यार्षयश्च ये तस्माज्ञा सर्वभूतः रजस्सामानि जग्निरे चन्दाकुंसि जग्निरे तस्मात् यदस्तस्मादजायत तस्मादस्माज्जायन्त एके चोभयादतः गावो जग्निरे तस्मात् तस्माज्जाता अजावयः यत्पुरुषं यथादः कथिता व्यकल्पयन् मुखं किमस्य गौवाः काभूरो वादावुच्येते ब्राह्मणोऽस्य मुखमासीत् बाहुराजन्यकृतः पूर्वो तदस्य यद्वैश्यः पद्यागुं सूत्रो अजायत चन्द्रमा मनसो जातः चक्षो सूर्यो अजायत मुखादिन्द्रस्याग्निश्च प्राणायुरजायत नाभ्या आसीदन्तरिक्षं समवर्तत पद्भ्यां भूमिर्दिशस्तोत्रात् तदा लोकागं कल्पयन् वेदाहमेतं पुरुषं महान्तम् आदित्यवर्णं तमसस्तु पारे सर्वाणि रूपाणि विदित्य धीरः नामानि कृत्वाभिवदन् यदास्ते दाता पुरस्ताजिमदाजः चक्रप्रविष्टामिदस्य दस्रा तमेवं विद्वानमृतय भवति नान्यपन्द अयनाय विद्यते यज्ञेन यज्ञमयदन्त देवाः सानि धर्माणि कृतमाज्ञासन् तेनाकं महिमानस्यन्ते यत्र पूर्वे साध्या सन्ति देवाः नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात्। ॐ वैघानसायाश्वतशक्रुश्रियाय तपोप्रनिष्ठाय ब्रह्मदर्शने नमः। भद्रं कर्णे विशृणुयाम देवाः भद्रं पश्येमाक्षभिर्यजत्राः शरीरङ्गे सृष्टवाकं रस्तनोभिर्विषेम देवैतं यदायुः। ॐ शान्ति शान्ति।
स्वस्ति न इन्द्रो रुद्रस्रवा स्वस्ति न पूषा विश्ववेदा स्वस्ति नस्तार्घ्यो ऐश्वर्येणि स्वस्ति न बृहस्पतिर्ददातु ॐ शान्ति शान्ति शान्तिः ॐ शान्ति शान्ति शान्तिः